श्रीमद् भगवद गीता रहस्यम संस्कृत मूल वंदे नंदनम देवम अथ गीता माधुर्यम कृष्णं नारायणं वंदे कृष्णं वंदे प्रजप्रियं कृष्णं द्वैपायनं वंदे कृष्णं वंदे कृतासुतं वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानंदं कृष्णं वंदे जगद्गुरुं जिज्ञासा पूर्तये टीका लिखिता साधकस्य या संजीवनी प्रवेशाय माधुर्यं लिखिति अधुना अथ प्रथमोऽध्याय पाण्डवै द्वादश वर्षाणाम् आरण्यवास एकवर्षस्य अज्ञातवासे च समाप्ते सति यदा पूर्वप्रतिज्ञानुसारेण स्वकीय धर्मं स्वकीयम् अर्धराज्यं याचितं तदा दुर्योधनार्थं राज्यं तु किम् तिष्ठया शुच्याम् अग्रभागमात्रां पृथिवीं विना युद्धं दातुं न स्वीकृतिम् अतो पाण्डवै मातुः कुन्त्या आज्ञानुसारेण युद्धमनवीकृतम् एवं पाण्डवपुत्राणां कौरवाणां च मध्ये युद्धं निश्चितमभवेत् युद्धोद्योग समभूत् महर्षे व्यासस्य धृतराष्ट्रस्य पर्याशिच्चातिवस्न्य तेनैव कारणेन स धृतराष्ट्रमवसंगम्योवाच युद्धं तु भविष्यत्येव तस्मिंश्च क्षत्रियाणां महानं संहारय तद् निराकर्तुं न कश्चित् शक्नुयात् तदं युद्धं प्रोचितं भवेत् चेदं भवदीयस्यां तदार्यं तुभ्यं दिव्यां दृष्टिं दातुं शक्नोमि यातं स्वस्थाने स्थितं सन्नैव सम्यक्तया युद्धं कर्तुं समर्थ्यं च तीर्थराष्ट्रम् अहं जन्मतो अन्धोऽस्मि इदानीं पूर्वं सुसंहारस्य दिदृच्छया किन्तु युद्धं केन प्रकारेण भवतीति वृत्तं ज्ञातुमवश्यमिच्छामि व्यासनोक्तं यदहं सञ्जायाय दिव्यां दृष्टि ददामि ययां सम्पूर्णं युद्धं समस्ता सैनिकानां मनोगतान् विचारान् अपि द्रक्ष्यति ज्ञास्यति श्रोष्यति त्वां च श्रावयिष्यति इत्युक्ता व्यासेन सञ्जयाय दिव्या दृष्टिर्दत्ताम् तत्र तु निश्चितसमयानुसारेण कुरुक्षेत्रं युद्धार्थम् अवय सैन्यं सन्नात्मासीत् अत्रायं प्रश्नं सञ्जायते यदा यदा युद्धार्थं सैन्यद्वयं सन्नतमिस्मिन् अवसरे अर्जुनाय युद्धोपदेशं कथं दत्तो भगवता शोकमापकर्तुमेवं भगवता उपदिष्टो अर्जुन कथं चार्जुनं शोकसंविष्टो जाते यदा अर्जुनोभयो सेनयोरुभयोर्मध्ये निजकुटुम्बिनो स्यात् चिन्तयेच्छोभयो सेनयोरुभयोर्मध्ये ये मरिष्यन्ति तेस्माकं ये वेति दृष्ट्वा मम तेनं शोकाकुलोऽभूत् अर्जुनं सेनयोरुभयोर्मध्ये किमर्थम् अपश्य स्वकुटुम्बिनः यदा भगवतां कृष्णोभयो सेनयोर्मध्ये रथं स्थापयित्वा अर्जुन उक्त उभयोः सेनयोरुयुयुत्से तान्
समवेतानं कुरुवंशीन पश्य तदा अर्जुन सुकुटुम्बिनो पश्यते। किमर्थं भगवान् अर्जुनो मुवयो सेनयो कुरुवंशी दर्शनार्थं प्रेरितवान्। अर्जुनेन प्रथमं भगवान् कथितम् ये अच्युत उभयोः सेनयोरुभयोर्मध्ये मम रथं स्थापय यतो मया कै स योद्धव्यं मया च स कैर्योद्धव्यमिति पश्यामि। इति कथमुक्तवान् अर्जुनं यदा युद्धारम्भार्थं वाद्यन्नभ्यनन्यत् तदा सोत्साहो अर्जुन उभयो सेनयोरुभयोर्मध्ये सुरथ स्थापनार्थं भगवन्तं कथितवान्। वाद्यानि कथमभ्यन्यन्तम् कौरवसेनापति भीष्मो यदा सिंह इव गर्दनां कृत्वा शङ्खौ दद्मौ तदोभयो सेनयोर्वाद्यान्येभ्यः भीष्मं शङ्खकथमनादयेत् दुर्योधनस्य प्रसन्नतार्थं भीष्मेणं शङ्खो दद्मे कथमासीद दुर्योधनो प्रसन्नम्। दुर्योधनो गुरु द्रोणाचार्यमुपसंगम्य कथितवान् भगवान् प्रतिपक्षे पाण्डवसेनां पश्येत्वार्थं यदा यानं पाण्डवान् भगवान् श्रेयद्रष्ट्यां पश्यति तयेव भवतं प्रतिपक्षे स्थिता सन्ति। दृष्टद्युम्नं पाण्डवसेनां युवाकारं कृतवानं स एव भवद्वदार्थमुत्पन्नोऽस्ति ईदृशीं दुर्योधनस्य राजनीतिपूर्णा तृष्णामुक्ति श्रुत्वा द्रोणाचार्यो न किमप्युक्तवान् अतो दुर्योधनो अप्रसन्नोऽभवत्। किमर्थं द्रोणाचार्यं किमपि नोक्तवान् इति दुर्योधनेन द्रोणाचार्य युद्धार्थं प्रेरितयितुं चातुर्येण वा राजनीतिपूर्णा वार्ता प्रोक्ता। ता वार्ता द्रोणाचार्यस्य प्रियङ्करा नभवन् ततस्तेनं विचारितं यद्यम्मास्मै तानि वचनानि खण्डयानि तदा संग्रामि पारस्परिक कलहं स्यात् तदनुचितम्। अस्य वचनानामनुमोदनमपि कर्तुं न शक्नोमि यतोऽयं मां चातुर्येण वञ्चितुं वदति न तु सरलतया कथयेतीति द्रोणाचार्यो नावचत्। दुर्योधनं एतादृशे मौति कथं कदाच कथितवान्। दुर्योधनेन वज्रव्यूहाकारां स्थितां पाण्डवसेनां विस्मय गुरुं द्रोणाचार्यमावेशयितुमेवा एततं सञ्जयेन धृतराष्ट्रं प्रति वर्णितं सञ्जयेन धृतराष्ट्रं प्रति तत् कथं वर्णितम्। यदा धृतराष्ट्रो विस्तारपूर्वकं युद्धवर्णनम् आरम्भत् श्रुतुमिच्छत् तदा सञ्जय एवं वचनानि धृतराष्ट्रं प्रोक्तवान्। धृतराष्ट्रं सञ्जयात् कथं श्रोतुकाम अभूच्युतं 10 दिनपर्यन्तं ततं सञ्जयो अकस्मादागत्यं धृतराष्ट्रं प्रतीतमुवाच। कौरव पाण्डवानां पितामह शान्तनु पुत्रो भीष्मो रथात् पतितः सम्पूर्णसुराणां प्रमुख समस्तधनुर्धारिणां च श्रेष्ठम् आसितं एतादृशो भीष्मम् इदानीं सरसय्यायां शयते। एतं श्रुत्वा
धृतराष्ट्रो दुःखमग्नं सनं विललापम् तदन्तरं युद्धस्य क्रमस्य समस्तवृत्तान्त शुश्रूषया सञ्जयं प्रपञ्चे धृतराष्ट्रोवाच हे सञ्जय धर्मभूमौ कुरुक्षेत्रे युयुत्सव पाण्डवास समवेता किं कुर्वते सञ्जय उवाच तदा भद्रव्यूहाकारं स्थितां पाण्डवसेनां निरीच्यं राजा दुर्योधनो द्रोणाचार्यमुपसंगम्योवाच हे आचार्ये तव बुद्धिमतां शिष्येणं दृष्टद्युम्ने युवरचनायां स्थितां महतीं सेनां पश्ये दुर्योधन पाण्डवसेनायां कास्कां पश्यन् पाण्डुपुत्राणमस्यं सेनायां महान्तं सुरवीरां सन्ति येषां धनुषि महान्ति तथा सर्वे बले भीमसमाना युद्धकलायामर्जुनसमानश्च येषामि वाणि युधानुसाध्यकी राजा विराट् महारथी द्रुपदश्चाप्यस्ति चेकितान पराक्रमी काशीराजस्तास्ति पुरुषेत् कुन्तिभोजश्च तो भ्रातरोस्त मनुष्येषु श्रेष्ठ सर्वपराक्रमी युधामन्युं बलवानम् उत्तमो जास्ति सुभद्रां पुत्रो अभिमन्यु द्वये पद अभिमन्यु द्रौपदेया पञ्चपुत्राश्च सन्ति एते सर्व एवं महारथाः सन्ति पाण्डवसेनायां सुरवीराणां नामानि इत्युक्तानि परस्तुमस्माकं सेनायां के के सन्ति दुर्योधन ये द्विजोत्तमम् अस्माकं सेनायां सन्ति विशेषां शास्तानं बोधं भवनं द्रोणाचार्यं पितामहो भीष्म कर्ण संग्राम विजयी कृपाचार्यो अश्वत्थामा विकर्ण सोमदत्त पुत्रो भूरिश्रवास्तथान्ये बहवः सुरवीरा सन्ति ये मदर्थे त्यक्तजीविता जीवनेच्छा त्यक्त्वा युद्धार्थं सन्नद्धा एवं ते सर्वे अनेकान्यस्त्राणि सञ्चालयितुं चतुरा युद्धकलायां निपुणा च उभयो सेनयो प्रमुखेषु युद्धवीरेषु दर्शितेषु दुर्योधनेन किमकारी सञ्जय दुर्योधनो मनश्च चिन्तयेत् उभय पक्षपातिना विरचितास्माकं सेना पाण्डवसेनां विजेतुमपर्याप्त समर्थैव परन्तु निजपक्षपातिना भीमेनाभिरचिता सा सेनास्माकं सेनां विजेतु पर्याप्तं समर्थैव मनेस्येवं विचार्यं दुर्योधनेन किं कृतं हीनं शोकीयानं सुरवीरान् प्रति कथितं भवन्तं सर्वे सर्वस्वयनेषु क्रीडता स्थिता सन्त पितामहं भीष्ममेवं सर्वतो रक्षतु निजरक्षा वार्ता श्रुत्वा भीष्म किम् अकरोत् पितामहो भीष्मो दुर्योधनस्य प्रह्लादनाथं सिंहवधं गर्दनं कृत्वा सुसङ्गतमौ भीष्मस्य शङ्खनादानन्तरं तत्रं विभूतं सञ्जय भीष्मस्तु दुर्योधन प्रसादनार्थमेवं शङ्खं नादितवान् परन्तु कौरवसैनिकैः उद्धारम्भो घोषणामेवामन्यते अतो भीष्मशङ्खध्वनिं श्रुत्वा शङ्खाभिर्ये प्रणवा मृदङ्गा आदिवाद्यानि सहसानाद्यन्तम् अभवत्सं सशब्दस्तुमुल कौरवसेनावाद्यानि दानन्तरं किमभूतं सञ्जय
कौरवसेनायां वाद्येषु निनादितेषु पाण्डवसेनायाम् अपि वाद्यानि नादानो चिन्तयन्नेवं परन्तु तस्यै सेनायै केनाप्याज्ञा न दत्ता तदा श्वेतहये मतिरथि स्थितो भगवान् श्रीकृष्ण पाञ्चजन्यनामं शङ्खमर्जुन च देवदत्तनामकं शङ्खमुच्चैदार्दामतो तदन्तरं भीमं पौडनामकं युधिष्ठिरो अनन्तविजयनामकं नकुलसुघोषनामकं सहदेवो मणिपुष्पकनामकं च पृथक् पृथक् शङ्खं दद्मौ उनके शङ्खान् दद्मौ पाण्डवसेनायां मातनोस्मान् काशीराजं मारति शिखण्डे मृत्युदिनो राजा विराटो अजयया सात्विकी राजा द्रौपदेया च पञ्चपुत्र महाबाहु सुभद्रपुत्रो अभिमन्युश्च सुशङ्कान् दद्मौ पाण्डवसेनायास्तस्य शङ्खध्वनेक परिणामभूतम् सेनाया शङ्खानां सभयङ्कर शब्दम् आकाशं पृथिवीं च विनुनादयन् न्यायपूर्वकम् राज्यमारतो मुद्येततां कौरवाणां हृदयाणि व्यदारये शङ्खनिनादनन्तरं पाण्डवै किंकारि सञ्जय हेमयीपदे शङ्खनिनादान्तरं युद्धारम्भावसरे भवतां सम्बन्धिन कौरवान् दृष्ट्वा कपिध्वजार्जुनं स्वकीयं धनुरुद्यं ऋषिकेशं भगवन्तं श्रीकृष्णमुवाच यच्युत मम रथमुभयो शिनयोरुभयोर्मध्यं स्थापय उभयोर्मध्ये रथं किमर्थं स्थापयाम्यार्जुन अस्मिन् रणोद्यमे स्थितान् योद्धुकामान् सुरवीरान् पश्चिमेह इदं मया कै सहयोद्यव्येमिति अस्मिन् युद्धे दुर्योधनस्य प्रियं चिकीर्षुण समवेतां राज्ञमपि पश्यम् एवमुक्ते अर्जुने भगवता किमकारि सञ्जय उवाच राजन् जितनिन्द्रेणार्जुने नैव मोक्ते सत्यन्तरयामि भगवान् श्रीकृष्णोभयो शिनयोरुभयोर्मध्ये पितामह भीष्मस्य द्रोणाचार्यस्य सर्वेषां राज्ञां च समुखीशनन्दनं स्थापयित्वोक्तवानं पार्थं यतानं समवेतान् कुरुण ध्रुवं शिन पश्य एवं भगवत्युक्तवती सती किमभूतम् सेनयोरुभयोर्मध्ये स्थितान् पितृतुल्यान् पितामहान् आचार्यान् मातुलान् भ्रान्तीन् पुत्रान् पौत्रान् मित्राणि ससुरान् सुहृदेश्च तथैवान्यानपि सम्बन्धिनो दृष्टार्जुनं परया कृपया युक्तो विषदन्नुवाच अर्जुनो किमुक्तवान् सञ्जय उक्तवान् अर्जुन हे कृष्णं योऽसुतस्थितं स्वकीयानं सम्बन्धिनं सम्मुखे दृष्टा मम सर्वाणि गायत्राणि सिदन्ति मुखं च शुष्यति मम शरीरे पुथो रोमहर्षश्च जायते हस्तात् काण्डिमं धनो संसते तोकं तु परिदह्यते मनो भ्रमाति वहं चापं स्थातुमपि समर्थो नास्मि एतदतिरिक्तम् अन्यतं किं पश्यसि अर्जुन अहं सकुन्नान्यापि विपरीतानि पश्यामि युद्धे कुटुम्बिनो अथवा कोऽपि लाभो न दृश्यते तान् नित्यं राज्यमपि कथं प्राप्स्यसि हे कृष्णम् अहं राज्यं विजयं सुखं च नेच्छामि अस्माकं राजेन वै जीवितेन च किम् त्वं विजयादिनि कथं न वचासि
राज्यं येषामति राज्यं भोगान् सुखानि च वाञ्छामस्तम् एवं सर्वे प्राणे च धने च तीर्था युद्धे मरणात् समुद्यत ते के सत्यार्जुनम् आचार्यं पितरं पुत्रा पितामहं मातुलां ससुरां पौत्रां शालास्तथा चान्येऽपि बहवः सम्बन्धिनश्च सन्ति यदि ते त्वां हन्तुमुद्यतास्तदा इति मां कामन्युं परन्तु ये मधुसूदन त्रैलोक्यराज्यार्थम् अप्येतान् हन्तुमे नेच्छामि पुनः पृथिव्यां राज्यार्थम् भ्रातराज्यप्राप्ते तु महती प्रसन्नता किन्तु राज्यमपि न वाञ्छसि ये जनार्दनं एतान् दातराटान् अस्माकं सम्बन्धिन अस्माकं कां प्रसन्नता स्यात् एताना तथायिनो अत्वास्मान् पापमेवाश्रयेत् अतो ये माधवयतान् सुसम्बन्धिनो भ्रातराष्ट्राणां तु नेच्छामि हितं यतान् कुटुम्बिनो हत्वा वयं कथं सुखिनः स्याम यत्ते त्वं मन्तो मुद्यतास्त्वं च कथं पृष्ठोतो अपसरसि महाराजं यद्यप्यते लोभेनं लुप्तविवेका दुर्योधनादय दोषान् पितृदोपातकान् च न पश्यन्ति तथापि ये जनार्दन कुलनाशदोषान् पश्यन्ति जानन्ति वयमस्मात् पापात् कथं वीरमाम् यदि कुलनाशो विस्यात् तदा कानि कुले नष्टि सति परम्परागतां कुलधर्मान् नश्यन्ति कुलधर्मे नष्टि किं स्यात् कुलधर्मे नष्टि सति कुलधर्मो कुलम् अधर्मो अपि भवति तिरस्करोति अधर्माभिभवात् किं स्यात् हि कृष्णम् अधर्माभिभवात् कुलस्त्रियो दूषिता भवन्ति त्रिषु दुष्टासु किं स्यात् हे वाष्णेय त्रिषु दुष्टासु वर्णशङ्कर उत्पद्यते वर्णशङ्करोत्पत्त्यां किं स्यात् सुवर्णशङ्करं कुलघातीनां सम्पूर्णकुलस्य न नरकाय एवं भवति तथा श्राद्धं तर्पणं च विना पितरो अपि स्वस्थनाथं पतन्ति एतै वर्णशङ्करोत्पन्नै दोषै कुलघातीनां परम्परागतां कुलधर्मां जातिधर्मात् नश्यति येषां कुलधर्मां नष्ट तेषां कां गति अस्माभिरे तत्पर तत्परम्परया श्रुतं यत् ये बहुसमयपर्यन्तं नरकवासिनः युद्ध परिणामतो पूर्वमेवं जानातु यूयं तदं युद्धं कथं सन्नद्धास्ततः एवम् आश्चर्य दुःख च एतं वयं मातं पापं कर्तुमुद्यता राज्यसुखलोभेन शोक्यानं कुटुम्बिनो सन्नद्धास्मि सम्प्रति किं कर्तुमानास्त्वम् अस्त्रशस्त्राणि त्यक्त्वाहं युद्धात् विरस्यामि यद्येवं सत्यापि शस्त्रपाणायस्ति धार्तराष्ट्रा माम् अन्युस्तदा तु तन्मरणं मम क्षमतरं भवेत् यत्कथितं अर्जुनेन किं कृतं सञ्जयोक्तवानम् यदुक्ता शोकेन व्याकुलमना अर्जुन सबाणं धनुस्त्याजं रथस्य मध्यभागम् उपविशत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषादयोगो नाम प्रथमोऽध्यायः।